विवस्वतः। स्वस्ति नः इन्द्रो वृद्धश्रवाः। स्वस्ति नः पूषा विश्ववेदाः। स्वस्ति न राक्षो हरिष्ठनेमि। स्वस्ति नो बृहस्पतिं ददातु। बृहदस्वा मरुतः पृश्निमातरः। शुभं यावानो विदिदे कुजगमगः। अग्निजिह्वा मनवः सुरक्षसो विश्वनो देव अवशागमन्यः। भद्रं कर्णेभिः शृणुयाम देवा। भद्रं पश्येम अक्षवस्त्रां दुष्टवागुंसे विहितं जदायुः। सत्यमिन्नो शरदो अन्ति देवा। यत्रासचक्राजरसं तनूनाम पुत्रासो यत् पितरो भवन्ति मानो मध्यारिक्तायुगन्तो। अदितिर्दोरतिरन्तरिक्षः मदितिर्माता स पिता स पुत्रः। विश्वदेवाः अदितिः पञ्चजनाः। अदितिर्जातमदित्वं द्योः शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिः ओषधयः शान्तिः वनस्पत्यः शान्तिः विश्वदेवाः शान्तिः ब्रह्म शान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः सामा शान्तिरिधीयतो यतः समीहसे ततो नो यवयं कुरु। सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुशान्तिर्भवतु। ॐ स्वस्ति श्रीमन्महागणाधिपतये नमः। ॐ लक्ष्मीनारायणाभ्यां नमः। ॐ वामहेश्वराभ्यां नमः। ॐ वाणीहिरण्यगर्भाभ्यां नमः। ॐ शशिपुरन्द्राभ्यां नमः। ॐ माता पिता चरण कमलेभ्यो नमः। ॐ इष्टदेवताभ्यो नमः। ॐ कुलदेवताभ्यो नमः। ॐ ग्रामदेवताभ्यो नमः। ॐ स्थानदेवताभ्यो नमः। ॐ सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ऋषिभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। एतत्कर्म प्रधान देवताभ्यो नमः। श्रीमन्महागणाधिपतये नमः। सुमुखस्य विदन्तस्य कपिलो गजकर्णकः लम्बोदरस्य बीतो विदनाशो विनायकः धूम्रकेतु गणाध्यक्षो भालचन्द्रः गजाननः। द्वादशेतानि नामानि अपठे शृणुयाद्यपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा संग्रामे संकटस्यैव विघ्नः न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रश्नं वदनं ध्यायेत् सर्वविघ्नोपशान्तये। अभीपि सत्यार्थसिद्ध्यर्थं पूजितो यः यथासुरे सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बकं गौरी नारायणी नमस्तुते। सर्वदा सर्वकार्येषु नास्ति तेषां येषां हृदयस्थो भगवान् मङ्गलायतनो हरिः। तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते त्रियुगं स्मरामि। लाभस्ते कं जयस्ते कं कुतस्ते कं पराया येषां बिन्दीवरस्यामो हृदयस्थो जनार्दनः। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। स्वस्ति श्रीमन्महागणाधिपतये नमः। मर्यादा मिथिला सांस्कृतिक कार्यक्रम जे भऽ रहल अछि ताहिमे समस्त लोकनिके आमंत्रण हाकार अछि। विशेष से विशेष संख्या में आबि कऽ कार्यक्रम के सफल बनाबी।